కామాక్షి సుప్రభాతం. జగదవనవిదో త్వం జాగరుకా భవాని, జగదవనవిదో త్వం జాగరుకా భవాని, తవ తు జనని నిద్రామాత్మవత్ కల్పయిత్వా ప్రతిదివసమహం త్వాం బోధయామి ప్రభాతే త్వయి కృతమపరాధం సర్వమేతం క్షమస్వ. యది ప్రభాతం తవ సుప్రభాతం తదా ప్రభాతం మమ సుప్రభాతం. తస్మాత్ ప్రభాతే తవ సుప్రభాతం వక్ష్యామి మాతః కురు సుప్రభాతం. కామాక్షి దేవ్యంబ తవాద దృష్ట్యా మూకః స్వయం మూకకవిర్తయాసి తథా కురు త్వం పరమేశ. జాయే త్వత్పాదమూలే ప్రణతం దయోర్ద్రే ఉత్తిష్టోదిష్ట వరదే ఉత్తిష్ట జగదీశ్వరీ. उत्तिष्ठ जगदाधारे त्रैलोक्यं मंगलं कुरु. शृणोषि कश्चित् ध्वनिरुत्थितोऽयं मृदङ्गभेरी पटहानकानां वेदध्वनिं शिक्षितभूसुराणां. शृणोषि भद्रे कुरु सुप्रभातं. शृणोषि भद्रे ननु शङ्खघोषं वैतालिकानां मधुरं च गानं. शृणोषि मातः पिक्कुकुटानां ध्वनिं प्रभाते कुरु सुप्रभातम्. मातर्निरीक्ष्य वदनं भगवान् शशाङ्कलाज्जान्वितः स्वयमहो निलयं प्रविष्टः द्रष्टुं त्वदीयवदनं भगवान्. दिनेशो ह्यायाति देवी सदनं कुरु सुप्रभातं. पश्याम्ब केचित् द्रुतपूर्णकुम्भाः केचित् दयाद्रे द्रुतपुष्पमालाः काचित् शुभाङ्ग्यो ननु वाद्यहस्ता तिष्ठन्ति तेषां कुरु सुप्रभातं. बेरी मृदङ्गपणवान् कवाद्यहस्ताः स्तोतुं महेशदयिते स्तुतिपाठकास्त्वां तिष्ठन्ति देवि समयं तव काङ्क्षमाणाः. ह्युत्तिष्ठ दिव्यशयनात् कुरु सुप्रभातं. मातर्निरीक्ष्य वदनं भगवान् त्वदीयं नैवोत्थितः शशिधिया शयितस्तवाङ्के. सम्बोधयाशु गिरिजे विमलं प्रभातं जातं महेशदयिते कुरु सुप्रभातम्. अन्तश्चरण्यास्तव भूषणाञ्जलज्वलध्वनिं नूपुरकङ्कणानां श्रुत्वा प्रभाते तव दर्शनार्थी द्वारिस्थितोऽहं कुरु सुप्रभातं. वाणी पुस्तकमम्बिके गिरिसुते पद्मानि पद्मासनारम्भा त्वदम्बरडम्बरं गिरिसुता गङ्गा च गङ्गाजलं. काली तालयुगं मृदङ्गयुगलं बृन्दा च नन्दा तथा नीला निर्मलदर्पणं. द्रुतवती तासां प्रभातं शुभम्. उत्थाय देवी शयनात् भगवान् पुरारिः स्नातुं प्रयाति गिरिजे. सुरलोकनद्यां नैको हि गन्तमनगे रमते. दयोर्द्रे ह्युत्तिष्ठ देवी शयनात् कुरु सुप्रभातं. पश्याम्ब केचित् फलपुष्पहस्ताः केचित् पुराणानि पठन्ति मातः. पठन्ति वेदाम्बः वस्तवाग्रे तेषां जनानां कुरु सुप्रभातं. लावण्यशेव दिमवेक्ष्य चिरं त्वदीयं कन्दर्पदपर्दलोलनोऽपि वशं गतस्ते. कामारिचुम्बितकपोलयुगं त्वदीयं द्रष्टुं स्थिता वयमरे कुरु सुप्रभातं. गाङ्गे यतोऽयमवाह्य मुनीश्वरास्वाङ्गङ्गाजलैः स्तनपयितुं बहवो घटांश्च धृत्वा शिरसु भवतीमभिकाङ्क्षमाणाः. द्वारिस्थिता हि वरदे कुरु सुप्रभातं. मन्दारकुन्दकुसुमैरपि जातिपुष्पैर्मालाकृता विरचितानि मनोहराणि. माल्यानि दिव्यपदयोरपि दातुमम्ब तिष्ठन्ति देवी मुनयः कुरु सुप्रभातम्. काञ्चीकलाप परिरम्भ नितम्ब बिम्ब काश्मीर चन्दन विलोपित कण्ठदेशं कामेश चुम्बित कपोलमुदारणा सान्दृष्टं स्थिता वयमये कुरु सुप्रभातं. मन्दस्मितं विमलचारु विशालान्नेत्रं कण्ठस्थलं कमलो कोमलगर्भगौरं चङ्क्राङ्कृतं च युगलं पदयोर्मृगाक्षि द्रष्टुं स्थिता वयमये कुरु सुप्रभातं. मन्दस्मितं त्रिपुरनाशकरं पुरारे कामेश्वर प्रणयकोपहरं स्मितं ते मन्दस्मितं विपुलहासमवेक्षितुं ते मातः स्थिता वयमये कुरु सुप्रभातं. माता शिशूनां परिरक्षणार्थनं चैव निद्रावशमेति लोके मात्रात्रयाणां जगतां गतिस्त्ववंसदा विनिद्रा कुरु सुप्रभातं. मातर्
मुरारि कमलासनवन्दिताङ्ग्र्या हद्यानि दिव्यमधुराणि मनोहराणि श्रोतुं तवाम्बवचनानि शुभप्रदानद्वारि स्थिता वयमयरे कुरु सुप्रभातं दिगम्बरो ब्रह्मकपालपाणिर्विकर्णीकेशः फणिवेष्टिताङ्गः तथापि मातस्तव देवि सङ्गात्महेश्वरो भूत कुरु सुप्रभातम् अयि तु जननि दत्तस्यन्तपानेन देवीन्द्र बिड शिशुरमुक्तैः ज्ञानसम्पन्नमूर्तिः द्रविडतनय भुक्तक्षीरशेषं भवानि वितरसि यदि मातः सुप्रभातं भवेन्मे जननि तव कुमारः स्तन्यपानप्रभावात् शिशुरपि तव भर्तुः कर्णमूले भवानि प्रणवपदविशेषं बोधयामास देवि यदि मयि च कृपाते सुप्रभातं भवेन्मे त्वं विश्वनाथस्य विशालनेत्रहालस्य नाथस्य नु मीननेत्रा एकाम्रनाथस्य नु कामनेत्रा कामेश जाये कुरु सुप्रभातं श्रीचन्द्रशेखर गुरुर्भगवान् शरण्ये त्वत्पदपादभक्तिभरितः फलपुष्पपाणिः एकाम्रनाथ दयिते तव दर्शनार्थे तिष्ठत्ययं यतिवरो मम सुप्रभातम् एकाम्रनाथ दयिते ननु कामपीठे सम्पूजितासि वरदे गुरुशङ्करेण श्रीशङ्करादिगुरुर्वयसमर्चिताङ्घ्रि द्रष्टुं स्थिता वयमये कुरु सुप्रभातं दुरितशमनदक्षौ मृत्युसन्तासदक्षौ चरणमुपगतानां मुक्तिदौ ज्ञानदौ तौ अभयवरदहस्तौ द्रष्टुमम्ब स्थितोऽहं त्रिपुरदलनजाये सुप्रभातं ममार्ये मातस्तदीयचरणं हरिपद्मजाद्देः वन्दं रताङ्गसरसीरुह शङ्खचिह्नं द्रष्टुं च योगिजनमानसराजहंसं द्वारि स्थितोऽस्मि वरदे कुरु सुप्रभातं पश्यन्तु केचिद्वदनं त्वदीयं स्तुवन्तु कल्याणगुणास्तवान्ये नमन्तु पादाब्जयुगं त्वदीयाद्वारे स्थितानां कुरु सुप्रभातं केचित् सुमेरो शिखरे तु तुङ्गे केचिन्मणिद्वीपवरे दीपवरे विशाले पश्यन्तु केचित् त्वं मृदाब्धिमध्ये पश्याम्यहं त्वामिह सुप्रभातं शम्भोर्वामङ्गस्तंस्तां शशिनिभवदनां नीलपद्मायतां श्यामाङ्गां चारुहांसां निबिटतरकुचां पक्ष बिम्बाधराष्टीं कामाक्षीं कामदात्रीं कुटिलकचबरां भूषणैर्भूषिताङ्गीं पश्यामः सुप्रभाते प्रणतजनि मता मध्यनः सुप्रभातं कामप्रदा कल्पतरु विभासिनान्या गतिर्मे ननु चातकोऽहं वर्षस्य मोघः कनकाम्बुधाराः काशित्तुधारा मयि कल्पयाशु त्रिलोचनप्रियं वन्दे वन्दे त्रिपुरसुन्दरीं त्रिलोकनायिकां वन्दे सुप्रभातं ममाम्बिके कामाक्षि देव्यम्ब तवाददृष्ट्यां कृतं मयेदं खलु सुप्रभातं सद्य फलं मे सुखमम्ब लब्धं तथा च मे दुःखदशा गता हि ये वा प्रभाते पुरतस्तवार्ये पठन्ति भक्त्या ननु सुप्रभातं शृण्वन्ति ये वा त्वयि बद्धचित्ता तेषां प्रभातं कुरु सुप्रभातम्।